नमः। अद्य अस्माकं विषयः वर्तते आकलनस्य सम्प्रत्ययः, कान्सेप्ट् ऑफ असेसमेंट। अत्र किमस्ति, अधिगम प्रक्रियायां चतुर्णां स्तम्भानाम् अत्र मुख्यता वर्तते। चत्वारः स्तम्भाः मुख्याः। प्रथमः यथा कुतः चलामः परीक्षणम् इति। भवत्सु कोऽपि जानाति परीक्षणम् इत्यस्य कः अर्थः? परीक्षणं भवान् छात्राणां ज्ञानं क्षमतायाः मूल्यांकनस्य सारं समीचीनं भवति। बालकानां योग्यतायाः ज्ञानस्य क्षमतानां मूल्यांकनस्य एकं साधनम् अस्ति परीक्षणम्। किन्तु पश्यन्तु, एकेन परीक्षणेन सर्वस्य ज्ञानस्य मूल्यांकनं भवितुं न अर्हति। अतः मूल्यांकनस्य बहूनि परीक्षणानि सन्ति। परीक्षणानां विषये वयम् अग्रे पठामः, यतोहि अद्य आकलनस्य सम्प्रत्ययः इति विषयः। अतः यथा निदानात्मक परीक्षणं, गति परीक्षणं, अवधान परीक्षणम् एवं परीक्षणानां नामानि सन्ति। इत्यः स्तम्भः अस्ति मापनम् इति। अस्माकं जीवने मापनस्य महत्वं बहु अधिकम्। मापनम्, मापन विषये भवत्सु कोऽपि जानाति मापनम् इत्यस्य अर्थः? कः जानाति? भवान् वदतु। मापनम् समीचीनम्, उत्तमम्। अस्तु, उपविशतु। पदार्थस्य व्यक्तौ वा अथवा पदार्थे निहित गुणस्य व्यक्तौ निहित योग्यतायाः अंक प्रदानस्य प्रक्रिया मापनमस्ति। प्रतिनित्यं किन्तु अत्र किमस्ति, मानकैः, मानक आधारेण मापनं जायते। पश्यन्तु, उष्णतायाः मापनं डिग्री अस्ति, स्पीड अस्ति, गति परीक्षणं तस्य मापनम् अथवा तस्य प्रामाणिकं मापनं भिन्नम् अस्ति। लीटर इत्यस्य मापनं तथा तरल द्रव्याणां मापनं यथा मानकैः भवति, एवं प्रकारेण अस्माकं जीवने मापनस्य न। एवमेव शिक्षा क्षेत्रे अपि यतोहि योग्यतानां, गुणानां, सामर्थ्यानां, दक्षतानां च मापनम् अस्माभिः क्रियते। तृतीय स्तम्भः अस्ति आकलनम्। अद्य आकलनस्य सम्प्रत्ययः इति विषये एव अस्माकं पाठः वर्तते। तर्हि आकलनं पश्यन्तु, कस्य आकलनम्? अधिगमाय आकलनम्। यतोहि किमस्ति, प्रथमम् अधिगमाय आकलनम्, अनन्तरम् अधिगमस्य आकलनम्। किमर्थम् अधिगमाय आकलनम्? यतोहि एकस्यां कक्षायां 60 अथवा 70 50 छात्राः पठन्ति। सर्वेषां बुद्धि अथवा योग्यता समाना न भवति, रुचयः भिन्नाः भवन्ति। अतः प्रथमम् अस्यां प्रक्रियायां छात्राणाम् अधिगम प्रक्रियायाः अभिज्ञानाय कश्चन उपक्रमः। पश्यन्तु, मूल्यांकनं शिक्षणानन्तरं भवति, किन्तु आकलनं शिक्षणसमये अधिगमावधौ आकलनस्य प्रक्रिया प्रचलति। अत्र मुख्यं किमस्ति,
एकस्यां कक्षायां 70, 60, 50 छात्राः किन्तु यदा मूल्यांकनम् अस्माभिः क्रियते चेत् मूल्यांकने महदन्तरं दृश्यते। 10 छात्राः 20 छात्राः एव उत्तमान् अङ्कान् प्राप्नुयुः। तर्हि कारणं किमस्ति? अधिगमसमये यदि आकलनं सम्यक् भवेत्, छात्रः किम् अधिगच्छति, छात्रः कियत् अधिगतवान्, छात्र ने कितना सीख लिया है, कुत्र संशयः वर्तते, एतस्मिन् सन्दर्भे आकलनम् आवश्यकम्। अतः पश्यन्तु, छात्राणाम् अधिगमं विकासयितुं कौशलसम्बद्धानाम् अधिगम साक्ष्याणां सूचनानां वा पुनः पश्यन्तु एवं क्रमेण संग्रहणाय, वर्गीकरणाय, विश्लेषणाय, व्याख्यानाय, अभिलेखीकरणाय, उपयोगाय च स्वीकृता काश्चन प्रक्रिया विशिष्टा। अत्र यावत् साक्ष्याणाम् अभावः अस्ति तावत् अधिगम प्रक्रिया उन्नता न भवति। अतः प्रथमं साक्ष्यम् आवश्यकम्, अधिगम साक्ष्यं सूचनानां संग्रहणम्। अतः आकलनेन किं क्रियते? सूचनानां संग्रहणं। कुत्र न्यूनता अस्ति, कुत्र संशयः वर्तते, छात्रः कियत् अधिगतवान्, अथवा यस्मिन् सम्प्रत्यये छात्राणां न्यूनता अस्ति, अध्यापकः सर्वदा विषयानुगुणं न पाठयति, कदाचित् सरलविधिना न पाठयति चेत् छात्राः सद्येव न अवगच्छन्ति। अतः तदर्थमपि सूचनानां संग्रहणं करोतु, पुनः वर्गीकरणं करोतु। कति छात्राः अस्मिन् सम्प्रत्यये अथवा सम्प्रत्ययस्य शिक्षणे काठिन्यम् अनुभवन्ति। अतः पुनः यतोहि पश्यन्तु, सर्वत्र सर्वेषां भिन्न भिन्न सम्प्रत्ययेषु काठिन्यं जायते। अतः तदर्थं वर्गीकरणं, कति छात्राः कस्मिन् स्तरे सन्ति, कति छात्राः अस्मिन् स्तरे सन्ति, पुनः विश्लेषणम् अपि करोति, न्यूनतायाः कारणम् अपि जानाति अथवा कारणानि अपि जानाति। यतोहि अध्यापकः सरलतया न पाठयति, शिक्षण सहायक सामग्रेः प्रयोगः न कृतः इति, अथवा प्रसङ्गः कठिनः वर्तते, व्याख्यानं पुनः व्याख्यानं करोति, पुनः अभिलेखीकरणाय भिन्न भिन्न सम्प्रत्यानाम् अभिलेखरूपेण स्थापयति, पुनः तेषाम् उपयोगाय च उपयोगं करोति, अधिगमसमये पाठनसमये उपयोगं करोति। तदर्थं सः सरलविधिना पाठयति, दृष्टान्तानां प्रयोगं करोति। अतः एवमेव आकलनस्य सम्प्रत्ययः अधिगम आकलनं स्वीकृता काश्चन विशेषप्रक्रिया। अतः इदानीं पश्यन्तु, आकलनस्य महत्त्वम् अधिकम्। यदि आकलनं सम्यक् अस्माभिः क्रियते, अध्यापकैः सम्यक् आकलनं क्रियते चेत् मूल्याङ्कने अन्तरम् अधिकं न भविष्यति। अतः बहूनाम् उपायानाम् आवश्यकता वर्तते। अतः तदर्थं सः चिन्तयति। पुनः पश्यन्तु, तत्र यदि उपायानां चयनं करोति चेत् आकलित परिणामानां विश्लेषणं, येषां विषयाणाम् आकलनं जातं तेषां परिणामानां विश्लेषणम् आवश्यकम्। अतः परिणामानां प्राप्तिः भविष्यति चेत् अधिगम परिणामानाम् आकलनानन्तरं कार्यक्रमाणां समायोजनं संशोधनं च। अग्रिम सोपानस्य विषये अग्रिम विषय क्षेत्रस्य संदर्भे
एवं प्रकारेण आकलनस्य एकं चक्रम् अस्ति। अनेन आधारेण अध्यापकः कक्षा शिक्षणे अथवा अधिगम उन्नतये आकलन प्रक्रियायाः निर्वहणं पश्यन्तु। आकलनस्य प्रकाराः तर्हि प्रथमं पश्यन्तु अधिगमाय आकलनम्। अधिगमाय आकलनं मया पूर्वमपि उक्तं। सः कक्षायां ये छात्राः सन्ति तेषां ज्ञानम् आवश्यकं, यतोहि मया यत्किमपि पाठ्यते अस्मिन् सन्दर्भे छात्राणां पूर्वज्ञानं क्रियते। अतः एवं पुनः पश्यन्तु अधिगमे आकलनम्, अधिगमत्वेन आकलनम्, अधिगमस्य आकलनम् इति चतुर्णाम् आकलनानाम् अत्र एषा प्रक्रिया प्रचलति। पश्यन्तु मुख्यं किमस्ति? संरचनात्मकं, योगात्मकं, मानक संदर्भितं, निष्कर्ष संदर्भितं, निरपेक्षं, सामान्यीकृतं, औपचारिकं, अनौपचारिकं, बाह्य आकलनम्, आंतरिक आकलनम्, कार्यक्रमस्य आकलनम्, पाठ्यक्रमस्य आकलनम्, छात्राणाम् आकलन प्रक्रियायां केवलं छात्राणाम् आकलनं नास्ति, अध्यापकस्य आकलनम्। अध्यापकः कथं पाठयति सः स्वयमेव जानीयात्। कक्षायां मया यत्किमपि पाठितं तस्य क्षेत्र विशेषाणां संदर्भे किं मया इतोपि डेप्थ पर्यन्तं बोधनीयम्। अतः एतद् आवश्यकं, यतोहि फॉर्मेटिव सम्मेटिव तर्हि फॉर्मेटिव आकलनस्य इदानीम् आवश्यकता अस्ति। तेन किं भविष्यति? यत्र कुत्रापि न्यूनता अस्ति, पुनः तस्य सा न्यूनता अस्ति, न्यूनतानाम् अपहर्तुम् एतद् आकलनम्, अनन्तरं योगात्मक आकलनम्, एवं प्रकारेण आकलनस्य प्रक्रिया। अग्रे चलामः। अधिगमाय आकलनं किमर्थं? तर्हि अधिगमाय अधिगम लर्निंग फॉर लर्न किमर्थम्? अत्र पश्यन्तु रचनात्मकं, निर्माणात्मकं, सृजनात्मकं, फॉर्मेटिव्। पश्यन्तु कदाचित् अस्माकं कंप्यूटर मध्ये विंडो क्रैक् भवति तर्हि फॉर्मेट् अस्माकं। अतः परिशुद्ध सूचनानां संग्रहणं, स्पष्ट सूचनानां संग्रहणम् इति। किमर्थं? छात्राणाम् अधिगम आवश्यकतानां ज्ञानम्। अधिगम आवश्यकता, छात्राः किम् अधिगन्तुम् इच्छन्ति सा आवश्यकता, जो सीखने की आवश्यकता है, किम् एतस्य प्रयोगः अन्यस्मिन् क्षेत्रे भविष्यति। छात्राणां वैयक्तिकं सामूहिकं च अधिगमोपलब्धे अभिनयः। अनन्तरम् अधिगम अवरोधानां न्यूनतानां च निदानाय निदानात्मक परीक्षणम् अस्ति अस्माकम्। अतः अधिगम अवरोधानां न्यूनतानां च निदानाय जानना, डायग्नोस करना, अनन्तरं छात्राणां निष्पादन स्तरस्य उन्नयनाय, निष्पादन स्तरस्य उन्नयनाय, उपलब्धीनां प्राप्त्यर्थम् कथं भविष्यति पश्यतु। तर्हि किमर्थं कथं पश्यतु। शिक्षण अधिगम प्रक्रियायाम् एव अधिगम साक्ष्याणां सूचनानां वा संग्रहः। यदा अधिगम प्रक्रिया प्रचलति तस्मिन् सन्दर्भे तस्मिन् समये एव सूचनानां सम्प्राप्तिः। एषः छात्रः किमस्ति? भिन्नम् अधिगच्छति, स्पष्टं न अधिगच्छति इति। विश्लेषणं, प्राप्ति, निदानानुगुणम् उपचारः, पुनः परिष्करणाय च योजना निर्माणं। यतोहि कदाचित् अध्यापकः स्वपाठे अपि यथा केन विधिना पाठयति, विधि परिवर्तनम्, उपकरणानां चयनम् इति छात्राणां कृते प्रतिपुष्टि प्रदानं, फीडबैक। अतः एवं अधिगमाय आकलनमिति
अस्माभिः करणीयं पश्यन्तु तत्र किं भविष्यति अधिगमाय आकलनम् इत्यत्र अभिप्रेरणायाः संवर्धनम् आत्म आकलनाय क्षमतोन्नयनम् आत्म आकलनाय क्षमतोन्नयनम् शिक्षणाधिगमस्य प्रभावी योजना भविष्यति पुनः अधिगमे केन्द्रीकरणं भविष्यति अनन्तरं कक्षा कार्याणाम् अभ्यासानां प्रामुख्यम् बहुविध अभ्यासानां तत्र किं भविष्यति योजना भविष्यति एकेन अभ्यासेन सर्वस्य विषयस्य ज्ञानं न भविष्यति अतः अस्माभिः ज्ञायते यथा यतो हि मूल्याङ्कनं क्रियते तर्हि तत्र रिक्तस्थानं पूरयत् वस्तुनिष्ठप्रश्नानां विषय अस्माकं चिन्तनं भवति लघुत्तराणां विषये एवं प्रकारेण बहुविध प्रश्नानां तत्र योजना तर्हि कक्षा कार्यं रचनात्मकं स्यात् तेन एव सम्यक् अधिगमस्य प्रोन्नतिः भविष्यति कौशलोन्मुखीकरणं कौशलम् आगमिष्यति कौशलानां सम्प्राप्तिः भविष्यति संवेदनात्मकं सृजनात्मकं च यतो अस्माकम् अग्रेव यावत् संवेदना न भविष्यति तावत् तस्य विषयस्य सम्यक् ज्ञानं भवन्तः नाटकेषु पश्यन्ति अतः अधिगमं परिष्कृतं छात्राणां परिष्कृतं इतोपि गुणवत्ता स्यात् तदर्थम् अस्माकं चिन्तनम् एवं प्रकारेण अधिगमोपलब्धीनाम् उपलब्धयः अस्माभिः प्राप्ताः अतः एवं प्रकारेण अस्मिन् प्रसङ्गे भविष्यति पुनः अधिगमस्य आकलनम् इति एवं प्रकारेण कार्यान्ते सत्रान्ते च क्रियाणाम् आकलनं छात्राणाम् अधिगमोपलब्धेः निर्णयस्वीकरणं योगात्मकं संकलनात्मकं च अस्माभिः पूर्वं सम्यक् आकलनं कृतं किमर्थं छात्राणाम् अधिगम उपलब्धि विषये निर्णयस्वीकरणं छात्राणां स्तरक्रमोन्नयनाय छात्राणां निष्पादनस्य अंकेषु प्रतीकेषु संकेतेषु निर्वचनम् यतो हि अंकेषु संकेतेषु निर्वचनम् अतः अनन्तरं कथं भविष्यति शिक्षण अधिगम प्रक्रियान्ते परीक्षण माध्यमेन अधिगम साक्षाणां सूचनानाम् आधारे छात्रस्य स्थितयोः निर्धारणम् अनन्तरं छात्राणां कृते एतत् सर्वम् अस्ति यत्किमपि अध्यापितं पाठितं तत्र अधिकस्य अधिगमस्य आकलनम् असेसमेंट ऑफ लर्निंग एवं प्रकार अस्ति सत्रान्तं सत्रमध्ये पश्यन्तु सम्यक् आकलनमस्ति अधिगम सूचनानाम् एकत्रीकरणाय छात्राणां वर्गीकरणाय तेन सम्यक् आकलने भविष्यति छात्राणां प्रतिभा प्रदर्शनं समीचीनं कक्षायां प्राप्त अधिगम विषये निर्णय स्वीकरणं कौशलाधारेण वर्गीकरणं यथा भवन्तः चिन्तयन्तु वर्गीकरणं क्रिकेट में है ये क्लब केषु विषयेषु तेषां कौशलम् अस्ति अथवा गणित इति क्लब अस्ति विज्ञान क्लब अस्ति एवं वर्गीकरणं भविष्यति प्रोन्नतिः एकस्मिन् विषये अस्माकं ज्ञानं छात्राणां कृते श्रेणी प्रदानम् आपको अंकतालिका कृति है अंकतालिका प्रदानम् इति श्रेणी निर्धारणं भविष्यति एषः प्रथमः एषः द्वितीयः एषः अधिगमोपलब्धीनां प्रमाणीकरणम् उपलब्धीनां प्रमाणीकरणं भविष्यति यतो हि पश्यन्तु छात्राणां कृते श्रेणी प्रदानं तर्हि अधिगम उपलब्धीनां प्रमाणीकरणं किम् अधिगमम् एवं प्रकारेण अधिगमत्वेन आकलनम् अत्रापि अस्माभिः छात्राणां सक्रिया प्रतिभागिता अस्ति सक्रियता आत्माधिगम प्रगतेः निरीक्षणं भवति आत्मप्रतिपुष्टेः अध्यापकप्रतिपुष्टेषु एवं प्रकारेण अस्माकम् आकलनस्य प्रक्रिया प्रचलति अधिगमे आकलनम् अत्रैव छात्र समूहे परस्परं क्रियाणाम् आकलनं
पश्यन्तु गुरुत्वम् अध्यापकः कक्षायां तथा व्यूहरचनां करोति यत् छात्राः परस्परम् आकलने रताः अत्र वादविवादेन समूहचर्चया किन्तु अत्र बहूनां विधिनां माध्यमेन आकलनम् अन्येषां छात्राणां कार्याणाम् अवलोकनेन स्वकीय अधिगमेन परिष्कारः यथा एषः कथम् अधिगच्छति एतस्य सन्दर्भे सह सहभागी अधिगम इत्यपि सहभागी आकलनम् इत्यपि अतः एवं प्रकारेण आकलने अध्यापकस्य भूमिका आत्माकलने कौशलानाम् अध्यापन प्रारूपाणां च प्रस्तुतीकरणम् समीचीनम् आत्माकलनेन कौशलानाम् अध्यापन प्रारूपाणां च प्रस्तुतीकरणम् पुनः विद्यार्थिभ्यः लक्ष्य निर्धारणाय निर्देशितः स्पष्टम् निर्धारित लक्ष्याणां प्रगतिः पर्यवेक्षणं तत् मुख्यमस्ति एवमेव उत्तमाभ्यासैः गुणवत्तायुक्त चालीश्च पाठ्यक्रम परिणामानां प्रतिबिम्बस्थापनम् इति छात्र समूहे अभ्यास प्रवृत्तेः सम्पादनम् आन्तरिक प्रतिपुष्टि प्रदानाय निर्देश प्रदानम् पश्यन्तु आन्तरिक प्रतिपुष्टि इंटरनल फीडबैक आत्म आकलनाय अवसर प्रदान आत्मा छात्राः एव आत्म आकलनम् अहं कथम् अधिगच्छामि अधिगतवान् कियत् शिक्षितवान् मयि किं कौशलमस्ति कानि कौशलानि सन्ति कानि सामर्थ्यानि सन्ति का योग्यता सहयोगी आकलनाय सहयोगी अस्ति छात्रः सहयोगी अतः आकलनाय रूपेण सौविध्य कर्तुः भूमिका पश्यन्तु अत्र एकस्यापि भूमिका अस्ति एवं प्रकारेण आकलन प्रक्रिया